अथ श्रीगुप्तदुर्गासप्तशती पाठः। ॐ ब्रीं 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 वेणुहस्ते स्तुतसुरबटुकैर्हां गणेशस्य माता स्वानन्दे नन्दरूपे अनहतनिरते मुक्तिदे मुक्तिमार्गे हंसः सोऽहं विशाले वलयगतिहसे सिद्धदेवी समस्ता हीं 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 सिद्धलोके कचरुचिविपुले वीरभद्रे नमस्ते। ॐ हीं कारोच्चारयन्ते मम हरति भयं चण्डमुण्डौ प्रचण्डे खां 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 खड्गपाणे ध्रक ध्रक ध्रकिते उग्ररूपे स्वरूपे हुं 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 कारनादे गगनभुवितले व्यापिनी व्योमरूपे हं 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 कारनादे सुरगणनमिते चण्डरूपे नमस्ते। ऐं लोके कीर्तयन्ते मम हरतु भयं राक्षसान् हन्यमाने घ्रां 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 घोररूपे घग घग घटिते घर घरे घोररावे निर्मांसे काकजङ्घे घसितनखनखा धूम्रनेत्रे त्रिनेत्रे हस्ताब्जे शूलमुण्डे कुलकुलककुले सिद्धहस्ते नमस्ते। ॐ क्रीं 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 ऐं कुमारी कुह कुहमखिले कोकिले नानुरागे मुद्रासंज्ञत्रिरेखा कुरु कुरु सततं श्रीमहामारि गुह्ये तेजांगे सिद्धिनाथे मन पवन चले नैव आज्ञानिधाने ऐंकारे रात्रिमध्ये स्वपितपशुजने तत्र कान्ते नमस्ते। ॐ ब्रां ब्रीं ब्रों ब्रैं कवित्वे दहनपुरगते रुक्मिरूपेण चक्रे त्रिः शक्त्या युक्तवर्णादिक् कर्णमिते दादिवं पूर्ववर्णे ह्रीं स्थाने कामराजे ज्वल ज्वल ज्वलिते कोशिनी कोशपत्रे स्वच्छन्दे कष्टनाशे सुरवरवपुषे गुह्यमुण्डे नमस्ते। ॐ घ्रां घ्रीं घ्रों घोरतुण्डे घग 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 घे घर घरान्याङ्घ्रिघोषे ह्रीं क्रीं द्रों द्रों च चक्रे रर रर रमिते सर्वज्ञाने प्रधाने द्रीं तीर्थेषु च ज्येष्ठे जुग जुग जजुगे म्लीं पदे कालमुण्डे सर्वाङ्गे रक्तधारा मथनकरवरे वज्रदण्डे नमस्ते। ॐ क्रां क्रीं क्रों वामनमिते गगनगडगडे गुह्ययोनिस्वरूपे वज्राङ्गे वज्रहस्ते सुरपतिवरदे मत्तमातङ्गरूढे स्वस्तेजे शुद्धदेहे लललललिते छेदिते पाशजाले किण्डल्याकाररूपे वृषवृषभध्वजे ऐन्द्रिमातर्नमस्ते। ॐ हुं हुं हुंकारनादे विषमवशकरे यक्षवैतालनाथे सुसिद्ध्यर्थे सुसिद्धैः ठठ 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 ठः सर्वभक्षे प्रचण्डे जों सह सौं शान्ते कर्मे मृतमृतहरे निहसमे संसमुद्रे देवी त्वं साधकानां भव भव वरदे भद्रकाली नमस्ते। ब्रह्माणि वैष्णवी त्वं त्वमसि बहुचरा त्वं वराहस्वरूपा त्वं महेन्द्री त्वं कुबेरी त्वमसि च जननी त्वं कुमारी महेन्द्री। ऐं ह्रीं क्लीं कारभूते वितलतलतले भूतले स्वर्गमार्गे पाताले शैलशृङ्गे हरिहरभुवने सिद्धचण्डे नमस्ते। हं लं शं षण्डिरूपे शमितभवभये सर्वविघ्नान्तविघ्ने गां गीं गों गैं षडङ्गे गगनगतिगते सिद्धिदे सिद्धसाध्ये वं क्रं मुद्रा हिमांशोर्प्रहसति वदने त्र्यक्षरे हसैं निनादे हां हों गां गीं गणेशे गजमुखजननी त्वां महेशीं नमामि। या देवी खड्गहस्ता सकलजनपदा व्यापिनी विश्वदुर्गा। श्यामाङ्गी शुक्लपाशाब्दे जगणगणिता ब्रह्मदेहार्धवासा ज्ञानानां साधयन्ते तिमिरविरहिता ज्ञानदिव्यप्रबोधा सा देवी दिव्यमूर्तिर्प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। ॐ हां ह्रीं हों वर्मयुक्ते शवगमनगतिर्भीषणे भीमवक्त्रे क्रां क्रीं क्रों क्रोधमूर्तिर्विकृतस्तनमुखे रौद्रदंष्ट्राकराले कं कं कङ्कालधारे भ्रमप्ति जगदिदं भक्षयन्ते ग्रसन्ते हुंकारोच्चारयन्ते प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। ॐ ह्रां ह्रीं ह्रौं रुद्ररूपे त्रिभुवननमिते पाशहस्ते त्रिनेत्रे रां ह्रीं ह्रौं रङ्गे किले किलितरवा शूलहस्ते प्रचण्डे लां लीं लों लम्बजिह्वे हसति कः कः शुद्धघोराट्टहासैः कङ्काली कालरात्रिः प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। ॐ घ्रां घ्रीं घ्रौं घोररूपे घघघघटिते घर्घरारावघोरे निमांसे शुष्कजङ्घे पिबति नरवसा धूम्रधूम्रायमाने ॐ द्रां द्रीं द्रौं द्रावयन्ते सकलभुवितले यक्षगन्धर्वनागान् शां शीं शों शोभयन्ते प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ भ्रां भ्रीं भ्रौं भद्रकाली हरिहरनमिते रुद्रमूर्ते विकर्णे चन्द्रादित्यौ च कर्णौ शशिमकुटशिरो वेष्टितां केतुमालां स्त्रक्सर्वचोरगेन्द्रा शशिकरणनिभा तारकाहारकण्ठे सा देवी दिव्यमूर्तिः प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ खं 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 खड्गहस्ते वरकनकनिभे सूर्यकान्ते स्वतेजा विद्युज्ज्वालावलीनां भवनिशितमहा कर्तृका दक्षिणेन वामे हस्ते कपालं वरविमलसुरा पूरितं धारयन्ते सा देवी दिव्यमूर्तिः प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ हुं हुं फट्कालरात्रिं पुरसुरमथनीं धूम्रमारी कुमारी ह्रां ह्रीं ह्रौं हन्ति दुष्टान् कलितकिलकिला शब्दट्टाट्टहासे हा हा भूतप्रभूते किलकिलितमुखा कीलयन्ते ग्रसन्ते हुंकारोच्चारयन्ते प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ ह्रीं श्रीं क्रीं कपालीं परिजनसहिता चण्डिचामुण्डा नित्ये रं रं रङ्कारशब्दे शशिकरधवले कालकोटे दुरन्ते हुं हुं हुङ्कारकारी सुरगणनमिते कालकारी विकारी त्रैलोक्यं वश्यकारी प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। वन्दे दण्डप्रचण्डा डमरुडिमिडिमा घण्टटङ्कारनादे नृत्यन्ति ताण्डवैषा थतथैविभवैर्निर्मला मन्त्रमाला रोक्षौ कुक्षौ वहन्ते खरखरितारवा चार्चिनी प्रेतमाला उच्चैस्तैश्चाट्टहासै हहसितरवा चर्ममुण्डा प्रचण्डे। ॐ त्वं ब्राह्मी त्वं च रौद्री स च शिखि गगना त्वं च देवी कुमारी त्वं चक्रे चक्रहासा घुरघुरितरवा त्वं वराहस्वरूपा रौद्रे त्वं चर्ममुण्डा सकलभुवितले संस्थिते स्वर्गमार्गे पाताले शैलशृङ्गे हरिहरनमिते देवी चण्डे नमस्ते। रक्ष त्वं मुण्डधारे गिरिगुहविवरे निर्झरे पर्वते वा संग्रामे शत्रुमध्ये विषविषमविषे संकटे कुत्सिते वा व्याघ्रे चौरे च सर्पेभ्य उदधिभुवितले वह्निमध्ये च दुर्गे रक्षे सा दिव्यमूर्तिः प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। इत्येवं बीजमन्त्रैः स्तवनमतिशिवं पातकव्याधिनाशनं प्रत्यक्षं दिव्यरूपं ग्रहगणमथनं मर्दनं शाकिनीनाम्। इत्येवं वेदवेद्यं सकलभयहरं मन्त्रशक्तिश्च नित्यं मन्त्राणां स्तोत्रकं यः पठति स लभते प्रार्थितां मन्त्रसिद्धिं। चं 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 चन्द्रहासा च चम चम चमा चातुरे चित्तकेशे यं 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 योगमाया जननि जगहिता योगिनी योगरूपा डं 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 डाकिनीनां डमरुकसहिता दोलहिण्डोलडिम्भा रं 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 रक्तवस्त्रा सरसिजनयना पातु मां देवी दुर्गा। ॐ ब्रीं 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 वेणुहस्ते स्तुतसुरबटुकैर्हां गणेशस्य माता स्वानन्दे नन्दरूपे अनहतनिरते मुक्तिदे मुक्तिमार्गे हंसः सोऽहं विशाले वलयगतिहसे सिद्धदेवी समस्ता हीं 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 सिद्धलोके कचरुचिविपुले वीरभद्रे नमस्ते। ॐ हीं कारोच्चारयन्ते मम हरति भयं चण्डमुण्डौ प्रचण्डे खां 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 खड्गपाणे ध्रक ध्रक ध्रकिते उग्ररूपे स्वरूपे हुं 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 कारनादे गगनभुवितले व्यापिनी व्योमरूपे हं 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 कारनादे सुरगणनमिते चण्डरूपे नमस्ते। ऐं लोके कीर्तयन्ते मम हरतु भयं राक्षसान् हन्यमाने घ्रां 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 घोररूपे घग घग घटिते घर घरे घोररावे निर्मांसे काकजङ्घे घसितनखनखा धूम्रनेत्रे त्रिनेत्रे हस्ताब्जे शूलमुण्डे कुलकुलककुले सिद्धहस्ते नमस्ते। ॐ क्रीं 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 ऐं कुमारी कुह कुहमखिले कोकिले नानुरागे मुद्रासंज्ञत्रिरेखा कुरु कुरु सततं श्रीमहामारि गुह्ये तेजांगे सिद्धिनाथे मन पवन चले नैव आज्ञा निधाने ऐंकारे रात्रिमध्ये स्वपितपशुजने तत्र कान्ते नमस्ते। ॐ ब्रां ब्रीं ब्रों ब्रैं कवित्वे दहनपुरगते रुक्मिरूपेण चक्रे त्रिः शक्त्या युक्तवर्णादिक् कर्णमिते दादिवं पूर्ववर्णे ह्रीं स्थाने कामराजे ज्वल ज्वल ज्वलिते कोशिनी कोशपत्रे स्वच्छन्दे कष्टनाशे सुरवरवपुषे गुह्यमुण्डे नमस्ते। ॐ घ्रां घ्रीं घ्रों घोरतुण्डे घग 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 घे घर घरान्याङ्घ्रिघोषे ह्रीं क्रीं द्रों द्रों च चक्रे रर रर रमिते सर्वज्ञाने प्रधाने द्रीं तीर्थेषु च ज्येष्ठे जुग जुग जजुगे म्लीं पदे कालमुण्डे सर्वाङ्गे रक्तधारा मथनकरवरे वज्रदण्डे नमस्ते। ॐ क्रां क्रीं क्रों वामनमिते गगनगडगडे गुह्ययोनिस्वरूपे वज्राङ्गे वज्रहस्ते सुरपतिवरदे मत्तमातङ्गरूढे स्वस्तेजे शुद्धदेहे लललललिते छेदिते पाशजाले किण्डल्याकाररूपे वृषवृषभध्वजे ऐन्द्रिमातर्नमस्ते। ॐ हुं हुं हुंकारनादे विषमवशकरे यक्षवैतालनाथे सुसिद्ध्यर्थे सुसिद्धैः ठठ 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 ठः सर्वभक्षे प्रचण्डे जों सह सौं शान्ते कर्मे मृतमृतहरे निहसमे संसमुद्रे देवी त्वं साधकानां भव भव वरदे भद्रकाली नमस्ते। ब्रह्माणि वैष्णवी त्वं त्वमसि बहुचरा त्वं वराहस्वरूपा त्वं महेन्द्री त्वं कुबेरी त्वमसि च जननी त्वं कुमारी महेन्द्री। ऐं ह्रीं क्लीं कारभूते वितलतलतले भूतले स्वर्गमार्गे पाताले शैलशृङ्गे हरिहरभुवने सिद्धचण्डे नमस्ते। हं लं शं षण्डिरूपे शमितभवभये सर्वविघ्नान्तविघ्ने गां गीं गों गैं षडङ्गे गगनगतिगते सिद्धिदे सिद्धसाध्ये वं क्रं मुद्रा हिमांशोर्प्रहसति वदने त्र्यक्षरे हसैं निनादे हां हों गां गीं गणेशे गजमुखजननी त्वां महेशीं नमामि। या देवी खड्गहस्ता सकलजनपदा व्यापिनी विश्वदुर्गा श्यामाङ्गी शुक्लपाशाब्दे जगणगणिता ब्रह्मदेहार्धवासा ज्ञानानां साधयन्ते तिमिरविरहिता ज्ञानदिव्यप्रबोधा सा देवी दिव्यमूर्तिर्प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। ॐ हां हीं हों वर्मयुक्ते शवगमनगतिर्भीषणे भीमवक्त्रे क्रां क्रीं क्रों क्रोधमूर्तिर्विकृतस्तनमुखे रौद्रदंष्ट्राकराले कं कं कङ्कालधारे भ्रमप्ति जगदिदं भक्षयन्ते ग्रसन्ते हुंकारोच्चारयन्ते प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। ॐ ह्रां ह्रीं ह्रौं रुद्ररूपे त्रिभुवननमिते पाशहस्ते त्रिनेत्रे रां ह्रीं रों रङ्गे किले किलितरवा शूलहस्ते प्रचण्डे लां लीं लों लम्बजिह्वे हसति कः कः शुद्धघोराट्टहासैः कङ्काली कालरात्रिः प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। ॐ घ्रां घ्रीं घ्रौं घोररूपे घघघघटिते घर्घरारावघोरे निमांसे शुष्कजङ्घे पिबति नरवसा धूम्रधूम्रायमाने ॐ द्रां द्रीं द्रौं द्रावयन्ते सकलभुवितले यक्षगन्धर्वनागान् शां शीं शों शोभयन्ते प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ भ्रां भ्रीं भ्रौं भद्रकाली हरिहरनमिते रुद्रमूर्ते विकर्णे चन्द्रादित्यौ च कर्णौ शशिमकुटशिरो वेष्टितां केतुमालां स्त्रक्सर्वचोरगेन्द्रा शशिकरणनिभा तारकाहारकण्ठे सा देवी दिव्यमूर्तिः प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ खं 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 खड्गहस्ते वरकनकनिभे सूर्यकान्ते स्वतेजा विद्युज्ज्वालावलीनां भवनिशितमहा कर्तृका दक्षिणेन वामे हस्ते कपालं वरविमलसुरा पूरितं धारयन्ते सा देवी दिव्यमूर्तिः प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ हुं हुं फट्कालरात्रिं पुरसुरमथनीं धूम्रमारी कुमारी ह्रां ह्रीं ह्रौं हन्ति दुष्टान् कलितकिलकिला शब्दट्टाट्टहासे हा हा भूतप्रभूते किलकिलितमुखा कीलयन्ते ग्रसन्ते हुंकारोच्चारयन्ते प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ ह्रीं श्रीं क्रीं कपालीं परिजनसहिता चण्डिचामुण्डा नित्ये रं रं रङ्कारशब्दे शशिकरधवले कालकोटे दुरन्ते हुं हुं हुङ्कारकारी सुरगणनमिते कालकारी विकारी त्रैलोक्यं वश्यकारी प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। वन्दे दण्डप्रचण्डा डमरुडिमिडिमा घण्टटङ्कारनादे नृत्यन्ति ताण्डवैषा थतथैविभवैर्निर्मला मन्त्रमाला रोक्षौ कुक्षौ वहन्ते खरखरितारवा चार्चिनी प्रेतमाला उच्चैस्तैश्चाट्टहासै हहसितरवा चर्ममुण्डा प्रचण्डे। ॐ त्वं ब्राह्मी त्वं च रौद्री स च शिखि गगना। त्वं च देवी कुमारी। त्वं चक्री चक्रहासा घुरघुरितरवा त्वं वराहस्वरूपा। रौद्रे त्वं चर्ममुण्डा सकलभुवितले संस्थिते स्वर्गमार्गे। पाताले शैलशृङ्गे हरिहरनमिते देवी चण्डी नमस्ते। रक्ष त्वं मुण्डधारे गिरिगुहविवरे निर्झरे पर्वते वा। सङ्ग्रामे शत्रुमध्ये विषविषमविषे सङ्कटे कुत्सिते वा। व्याघ्रे चौरे च सर्पेभ्य उदधिभुवितले वह्निमध्ये च दुर्गे। रक्षे सा दिव्यमूर्तिः प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। इत्येवं बीजमन्त्रैः स्तवनमतिशिवं पातकव्याधिनाशनं प्रत्यक्षं दिव्यरूपं ग्रहगणमथनं मर्दनं शाकिनीनाम्। इत्येवं वेदवेद्यं सकलभयहरं मन्त्रशक्तिश्च नित्यं। मन्त्राणां स्तोत्रकं यः पठति स लभते प्रार्थितां मन्त्रसिद्धिं। चं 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 चन्द्रहासा च चम चम चमा चातुरे चित्तकेशे। यं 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 योगमाया जननि जगहिता योगिनी योगरूपा। डं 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 डाकिनीनां डमरुकसहिता दोलहिण्डोलडिम्भा। रं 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 रक्तवस्त्रा सरसिजनयना पातु मां देवी दुर्गा। ॐ ब्रीं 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 वेणुहस्ते स्तुतसुरबटुकैर्हां गणेशस्य माता। स्वानन्दे नन्दरूपे अनहतनिरते मुक्तिदे मुक्तिमार्गे। हंसः सोऽहं विशाले वलयगतिहसे सिद्धदेवी समस्ता। हीं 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 सिद्धलोके कचरुचिविपुले वीरभद्रे नमस्ते। ॐ हीं कारोच्चारयन्ते मम हरति भयं चण्डमुण्डौ प्रचण्डे। खां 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 खड्गपाणे ध्रक ध्रक ध्रकिते उग्ररूपे स्वरूपे। हुं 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 कारनादे गगनभुवितले व्यापिनी व्योमरूपे। हं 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 कारनादे सुरगणनमिते चण्डरूपे नमस्ते। ऐं लोके कीर्तयन्ते मम हरतु भयं राक्षसान् हन्यमाने। घ्रां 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 घोररूपे घग घग घटिते घर घरे घोररावे। निर्मांसे काकजङ्घे घसितनखनखा धूम्रनेत्रे त्रिनेत्रे। हस्ताब्जे शूलमुण्डे कुलकुलककुले सिद्धहस्ते नमस्ते। ॐ क्रीं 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 ऐं कुमारी कुह कुहमखिले कोकिले नानुरागे। मुद्रासंज्ञत्रिरेखा कुरु कुरु सततं श्रीमहामारि गुह्ये। तेजांगे सिद्धिनाथे मन पवन चले नैव आज्ञानिधाने। ऐंकारे रात्रिमध्ये स्वपित पशुजने तत्र कान्ते नमस्ते। ॐ ब्रां ब्रीं ब्रों ब्रैं कवित्वे दहनपुरगते रुक्मिरूपेण चक्रे। त्रिः शक्त्या युक्तवर्णादिक् कर्णमिते दादिवं पूर्ववर्णे। ह्रीं स्थाने कामराजे ज्वल ज्वल ज्वलिते कोशिनी कोशपत्रे। स्वच्छन्दे कष्टनाशे सुरवरवपुषे गुह्यमुण्डे नमस्ते। ॐ घ्रां घ्रीं घ्रों घोरतुण्डे घग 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 घे घर घरान्याङ्घ्रिघोषे। ह्रीं क्रीं द्रों द्रों च चक्रे रर रर रमिते सर्वज्ञाने प्रधाने। द्रीं तीर्थेषु च ज्येष्ठे जुग जुग जजुगे म्लीं पदे कालमुण्डे। सर्वाङ्गे रक्तधारा मथनकरवरे वज्रदण्डे नमस्ते। ॐ क्रां क्रीं क्रों वामनमिते गगनगडगडे गुह्ययोनिस्वरूपे। वज्राङ्गे वज्रहस्ते सुरपतिवरदे मत्तमातङ्गरूढे। स्वस्तेजे शुद्धदेहे लललललिते। छेदिते पाशजाले किण्डल्याकाररूपे वृषभध्वजे ऐन्द्रिमातर्नमस्ते। ॐ हुं हुं हुंकारनादे विषमवशकरे यक्षवैतालनाथे सुसिद्ध्यर्थे सुसिद्धैः ठठ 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 ठः सर्वभक्षे प्रचण्डे जों सह सौं शान्ते कर्मे मृतमृतहरे निहसमे संसमुद्रे देवी त्वं साधकानां भव भव वरदे भद्रकाली नमस्ते। ब्रह्माणि वैष्णवी त्वं त्वमसि बहुचरा त्वं वराहस्वरूपा त्वं महेन्द्री त्वं कुबेरी त्वमसि च जननी त्वं कुमारी महेन्द्री। ऐं ह्रीं क्लीं कारभूते वितलतलतले भूतले स्वर्गमार्गे पाताले शैलशृङ्गे हरिहरभुवने सिद्धचण्डे नमस्ते। हं लं शं षण्डिरूपे शमितभवभये सर्वविघ्नान्तविघ्ने गां गीं गों गैं षडङ्गे गगनगतिगते सिद्धिदे सिद्धसाध्ये वं क्रं मुद्रा हिमांशोर्प्रहसति वदने त्र्यक्षरे हसैं निनादे हां हों गां गीं गणेशे गजमुखजननी त्वां महेशीं नमामि। या देवी खड्गहस्ता सकलजनपदा व्यापिनी विश्वदुर्गा श्यामाङ्गी शुक्लपाशाब्दे जगणगणिता ब्रह्मदेहार्धवासा ज्ञानानां साधयन्ते तिमिरविरहिता ज्ञानदिव्यप्रबोधा सा देवी दिव्यमूर्तिर्प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। ॐ हां ह्रीं हों वर्मयुक्ते शवगमनगतिर्भीषणे भीमवक्त्रे क्रां क्रीं क्रों क्रोधमूर्तिर्विकृतस्तनमुखे रौद्रदंष्ट्राकराले कं कं कङ्कालधारे भ्रमप्ति जगदिदं भक्षयन्ते ग्रसन्ते हुंकारोच्चारयन्ते प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। ॐ ह्रां ह्रीं ह्रौं रुद्ररूपे त्रिभुवननमिते पाशहस्ते त्रिनेत्रे रां ह्रीं रों रङ्गे किले किलितरवा शूलहस्ते प्रचण्डे लां लीं लों लम्बजिह्वे हसति कः कः शुद्धघोराट्टहासैः कङ्काली कालरात्रिः प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। ॐ घ्रां घ्रीं घ्रौं घोररूपे घग घग घटिते घर्घरारावघोरे निमांसे शुष्कजङ्घे पिबति नरवसा धूम्रधूम्रायमाने ॐ द्रां द्रीं द्रौं द्रावयन्ते सकलभुवितले यक्षगन्धर्वनागान् शां शीं शों शोभयन्ते प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ भ्रां भ्रीं भ्रौं भद्रकाले हरिहरनमिते रुद्रमूर्ते विकर्णे चन्द्रादित्यौ च कर्णौ शशिमकुटशिरो वेष्टितां केतुमालां स्त्रक्सर्वचोरगेन्द्रा शशिकरणनिभा तारकाहारकण्ठे सा देवी दिव्यमूर्तिः प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ खं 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 खड्गहस्ते वरकनकनिभे सूर्यकान्ते स्वतेजा विद्युज्ज्वालावलीनां भवनिशितमहा कर्तृका दक्षिणेन वामे हस्ते कपालं वरविमलसुरा पूरितं धारयन्ते सा देवी दिव्यमूर्तिः प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ हुं हुं फट्कालरात्रिं पुरसुरमथनीं धूम्रमारी कुमारी ह्रां ह्रीं ह्रौं हन्ति दुष्टान् कलितकिलकिला शब्दट्टाट्टहासे हा हा भूतप्रभूते किलकिलितमुखा कीलयन्ते ग्रसन्ते हुंकारोच्चारयन्ते प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। ॐ ह्रीं श्रीं क्रीं कपालीं परिजनसहिता चण्डिचामुण्डा नित्ये। रं रं रङ्कारशब्दे शशिकरधवले कालकोटे दुरन्ते हुं हुं हुङ्कारकारि सुरगणनमिते कालकारी विकारी त्रैलोक्यं वश्यकारी प्रदहतु दुरितं चण्डमुण्डे प्रचण्डे। वन्दे दण्डप्रचण्डा डमरुडिमिडिमा घण्टटङ्कारनादे नृत्यन्ति ताण्डवैषा थतथैविभवैर्निर्मला मन्त्रमाला रोक्षौ कुक्षौ वहन्ते खरखरितारवा चार्चिनी प्रेतमाला उच्चैस्तैश्चाट्टहासै हहसितरवा चर्ममुण्डा प्रचण्डे। ॐ त्वं ब्राह्मी त्वं च रौद्री स च शिखि गगना त्वं च देवी कुमारी त्वं चक्री चक्रहासा घुरघुरितरवा त्वं वराहस्वरूपा रौद्रे त्वं चर्ममुण्डा सकलभुवितले संस्थिते स्वर्गमार्गे पाताले शैलशृङ्गे हरिहरनमिते देवी चण्डे नमस्ते। रक्ष त्वं मुण्डधारे गिरिगुहविवरे निर्झरे पर्वते वा सङ्ग्रामे शत्रुमध्ये विषविषमविषे सङ्कटे कुत्सिते वा व्याघ्रे चौरे च सर्पेभ्य उदधिभुवितले वह्निमध्ये च दुर्गे रक्षे सा दिव्यमूर्तिः प्रदहतु दुरितं मुण्डचण्डे प्रचण्डे। इत्येवं बीजमन्त्रैः स्तवनमतिशिवं पातकव्याधिनाशनं प्रत्यक्षं दिव्यरूपं ग्रहगणमथनं मर्दनं शाकिनीनाम्। इत्येवं वेदवेद्यं सकलभयहरं मन्त्रशक्तिश्च नित्यं मन्त्राणां स्तोत्रकं यः पठति स लभते प्रार्थितां मन्त्रसिद्धिं। चं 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 चन्द्रहासा च चम चम चमा चातुरे चित्तकेशे यं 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 योगमाया जननि जगहिता योगिनी योगरूपा डं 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 डाकिनीनां डमरुकसहिता दोलहिण्डोलडिम्भा रं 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 रक्तवस्त्रा सरसिजनयना पातु मां देवी दुर्गा। अथ श्रीगुप्तदुर्गा सप्तशती पाठः। श्रीजगदम्बार्पणमस्तु। ॐ श्रीदुर्गायै नमः। ॐ श्रीजगदम्बिकायै नमः।